नमस्ते प्रिय प्रेक्षक अत्र श्री मेल्पत्तूर् नारायणभट्टवादेन विरचितात् श्रीमन्नारायणीयात् कपिलावतारमिति चतुर्दशतम दशकात् समुद्धृतः नवमः श्लोकः अहमत्र पठामि। निजभर्तृगिरा भवन्निषेवानिरतायाम् अथ देवहूत्यां कपिलस्त्वमजायथाः जनानां प्रधैष्यन् परमात्मतत्त्वविद्याम्। अथ श्लोकस्य पदच्छेदः निजभर्तृगिरा भवन्निषेवानिरतायाम् अथ देवहूत्यां कपिलः त्वम् अजायथाः जनानां प्रधैष्यन् परमात्मतत्त्वविद्याम्। अनन्तरं श्लोकस्य अन्वयश्च हे देव अथ निजभर्तृगिरा भवन्निषेवानिरतायां देवहूत्यां जनानां परमात्मतत्त्वविद्यां प्रधैष्यन् त्वं कपिलः अजायथाः। अन्त्ये श्लोकस्य सारांशश्च भो देव स्वभर्तुः कर्दमस्य वचनं निशम्य देवहूत्या भवान् आराधिते सदी जनानां श्रेष्ठतरम् आत्मज्ञानपरं च तत्त्वमुपदेष्टुं भवान् कपिलरूपेण अवततार। धन्यवादः।